स्वामदेवता प्रीत्यर्थ यथाशक्ति षष्ठी प्रयुक्ता भृगुवासर महापर्वण पुण्यकाले यथाशक्ति पंचामृताभिषेकं करिष्ये। अक्षोदशाकरा सर्वे तद्विभावसंधरा अद्वैतोदयजुर्वेद सामवेदो हतर्वणाः अङ्गैकविदा सर्वे कलसामृतमाश्रिताः आकलसे धातुकृत्यवरिष्यते यत्तेन यज्ञे च वर्धते आपो वायुगुणधर्मं विश्वाभूतान्याप प्राणावाप पशवापो नमापो अमृतमाप चन्द्राणापो विराडाप स्वराडाप चन्दाविष्यापो ज्योतिविष्यापो यजोविष्याप जमाप सर्वा देवता आपो भूर्भुवस्वरापवो गंगे जयमुने जैव गोदावरि सरस्वती नर्मदे सिन्धुकावेर्जने स्कन्दनदिं कुरु आयां श्री वल्ली देवसेना ब्रह्मण्येश्वर स्वामदेवताभिषेकार्थं दुर्दक्षैकारकाः कलशोदकेन देवमात्मानं पूजाद्रव्यानि सम्प्रोक्ष्य तदङ्गध्यानम् ओं संसर्वणोद्भवाय सां सीं सूं सैं सोंसः सुब्रह्मण्याय कुमाराय कुक्कुणध्वजाय कुङ्कुमवर्णाय महामोहनाय द्वादशाक्षराय सर्वसिद्रुहराय परसैन्यविध्वंसकाय कालसर्पादिकुजदोषनिवारणाय श्रीवल्लीदेवसेनाधिपतये नमः। तत्पुरुषाय विद्महे महासेनाय धीमहि तन्नः षण्मुखः प्रचोदयात्। श्रीवल्लीदेवसेना सुब्रह्मण्येश्वरस्वामिने नमः। ध्यायामि आवाहयामि। ओं सद्यो जाताय वै नमो नमः। आसनं समर्पयामि भवे भवेन पादयोः पाद्यो समर्पयामि अतिभवे भुवस्वमा अर्घ्यं समर्पयामि भवोद्भवाय नमः। आचमनीयो समर्पयामि वामदेवाय नमः। स्नानो ओं ओं नमो भगवते रुद्राय ओं नम नमस्ते रुद्रमण्यव उदोषवेर्हं जगद शिवेनुजसा त्वागिरिसाच्छा वदामसि यथा न सर्वमिज्जगदेक्ष्मगोसमनासत् अध्यवोचतदिवक्ता प्रथमो दैत्योऽभिषक् अहीकृत्य सर्वाण्यम्भयन् सर्वाचयादधान्याः असौ यस्ताम्रो अरुणौतमभृस्वमङ्गलाः ये जयमाकुरुद्राभितो दीक्षश्रिता सहस्रसो वैशाखमेढयीमहे असव्योपसर्पदिनेरग्रीवो विलोहिताः उदयनं गोपादृसन्नदृसन्नदहार्याः उदयनं विश्वाभूतान् दृष्ट्वा प्रलयादनाः नमोस्तनेरग्रीवाय सहस्राक्षाय मीडुजे अथो यस्य हत्वानो हन्देभ्यो कर्णमाः प्रमुञ्च धन्मनसभयो रात्रियोर्ज्याम् याश्च दयात्तशवपराता भगवावपा अपदत्यतनस्तगोदात्रा कहते जथे विजीर्य सञ्जाना मुखासुवानसमना भवा विद्यन्दनकपद्यना विशल्यापानवागुंवदा अनेसन्नस्येष वाभुरसन्वनो हेतिरस्मान्मुनक्तविस्मताः अथो येषुस्तवारे अस्मिन् निधेहितो नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। नमो हिरण्यवाहवे सेनान्ये दिशां च पतये नमो नमः। वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः। सस्पिञ्जराय रुद्राय ददाभिने क्षेत्राणां पतये नमो नमः। सूताय हन्त्याय वनानां पतये नमो नमो रोहिताय स्तपतये वृक्षाणां पतये नमो नमः। मन्त्रिणे वानजाय कक्षाणां पतये नमो नमः। भवन्तये वारिवत्कृताय औषधीः निचरवे वरिचरायारण्यानां पतये नमो नमः। सृगाविभ्यः जघागोषभ्यः उष्णदां पतये नमो नमः। समभ्यः नक्तञ्जरभ्यः प्रकुन्दानां पतये नमो नमः। उष्णीशने गिरिजराय गुरुञ्जानां पतये नमो नमः। ईशमभ्यः तन्वाभिभ्यश्च वो नमो नमः। आतन्वानेभ्यः प्रतिददानेभ्यश्च वो नमो नमः। आयच्छद्भ्यः विसृजद्भ्यश्च वो नमो नमः। स्यद्भ्यः विद्यद्भ्यश्च वो नमो नमः। आसीनेभ्यः शयानेभ्यश्च वो नमो नमः। स्वपद्भ्यः जाग्रद्भ्यश्च वो नमो नमः। स्तिष्ठद्भ्यः दावद्भ्यश्च वो नमो नमः। सभाभ्यः सभापतिभ्यश्च वो नमो नमः। स्वेभ्यः अश्वपतिभ्यश्च वो नमः नमो नमः। पुञ्जिष्टेभ्यः निषादेभ्यश्च वो नमो नमः। ईशकृद्भ्यः तन्वकृद्भ्यश्च वो नमो नमः। मृगयुभ्यः स्वनिभ्यश्च वो नमो नमः। स्वाभ्यः स्वपतिभ्यः नमो जघन्याय च बुद्ध्याय च नमः। सोभ्याय च प्रतिशर्याय च नमो याम्याय च क्षेम्याय च नमः। उर्वर्याय च खल्याय च नमः। श्लोक्याय च वसान्याय च नमो वन्याय च कक्ष्याय च नमः। स्रवाय च प्रतिस्रवाय च नमः। आशुसेनाय च अशरथाय च नमः। सूराय च वभिन्दते च नमः। भद्राय च नमस्ताम्राय च अरुणाय च नमः। सिंहाय च अशुभतये च नमः। उग्राय च भीमाय च नमो। अग्रे वधाय च दूरे वधाय च नमो। हन्त्रे च अनीयसे च नमः। वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय च शिवतराय च नमस्तीत्याय च कूल्याय च नमः। पार्याय च पार्याय च नमः। प्रतरणाय चोत्तरणाय च नमः। आतार्याय च आराध्याय च
नमः षष्ट्याय च फेण्याय च नमः सिगट्याय च प्रवाक्याय च नमः इरिण्याय च प्रवत्याय च नमः किकुंसिलाय च क्षयनाय च नमः कवर्धिने च पुलस्तये च नमो गोष्ठ्याय च कृत्याय च नमस्तल्प्याय च गेक्याय च नमः काट्याय च कप्परेष्ठाय च नमो हृदयाय च निवेश्याय च नमः पागोदव्याय च रजस्यादेर्द्रदिवादनो दिवा विश्वाह भेषति दिवारुद्रस्य भेषति दयानामणजीवसे इमागो रुद्राय तमसे कवर्धिने क्षयद्वीराय प्रभरामहे मतिम् यथा नः समसत्प्रपदे चतुष्पदे विश्वं विष्टङ्ग्रामे अस्मिन्ननातरम् रुडानोर्द्रादनामयस्कृतिक्षयद्वीराय नमसा विधेमते अवधे पितरं मोदमातरं प्रियामानस्तनवोर्द्ररीर्षाः आनस्तोकेतनयेमान आयुष्यमानो घोषमानो स्वे शरीर्षाः वीरान्मानो आह हरिणो रुद्रस्य हेतुर्गुणस्य वृत्वेजस्य धर्मजनघायोः अवस्थिरामघवज्यस्तनुष्वमेढस्तोकाय तनयाय मृडया मेढक्षमसुपदमसुवानः भव परमे वृक्ष आयुधन्निधाय कृत्तिं वसान आचर पिनाकं बिभ्रदागहि विकृतविलोहित नमस्ते अस्तु भगवाः यास्ते सहस्रगो हेतयोन्यमस्ति नववन्तताः सहस्राणि सहस्रदा बाहुवोस्तव हेतयाः तासामीसा नो भगवः पराचीनां खाकृति सहस्राणि सहस्रसो ये रुद्रादिभूम्या तेषागो सहस्रयोजने वधन्वार्धन्वसि अस्मिन्महत्यर्नवेऽन्तरिक्षे भवाधि नीलग्रीवास्दिगण्ठाः सर्वादः कमाचराः नीलग्रीवास्दिगण्ठादवगो रुद्रावसृताः ये वृक्षेषुस्पिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विसिकासकवर्धिनाः ये अन्येषु विद्यन्ते पात्रे भवतो जनानो ये पथाम्बरक्षयैरवताय व्युदाः एतेत्थानि प्रचलन्ति सृगावन्तानि शङ्किराः य एतावन्तश्च भूयागोशश्च ये दिव्येषामन्नं वाद वर्षमिषवस्तेभ्यो दश प्राचेर्दश दक्षिणा दश प्रतीचेतसोदीचेतसोर्धास्तेभ्यो नमस्ते नामयन्तु स्मो यश्च नाद्वेष्टितं वोजम्भे ददामि त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धन उर्वारुकमिव वन्दना मृत्योर्मुक्षीयमामृतात् यो रुद्राग्नो योऽप्सय ओषधीशयोर्द्रा विश्वा भुवना विवेस्तञ्जम आधीरञ्जमे वाक्यमे मनश्च मे चक्षुश्च मे श्रोत्रञ्च मे दक्षश्च मे बलञ्च मवोजश्च मे सहश्च म आयुश्च मे जराज म आत्मा च मे धनुश्च मे शर्म च मे वर्म च मेऽङ्गानि च मे स्थानि च मे परोगुंसि च मे शरीरानि च मे ज्येष्ठ्यञ्च म आधिपत्यञ्च मे मञ्जुश्च मे भामश्च मे मश्च मेऽम्भश्च मे जीमा च मे महिमा च मे वरिमा च मे वर्ष्मा च मे राघुया च मे वृद्धं च मे वृद्धिश्च मे सत्यं च मे श्रद्धा च मे कामश्च मे सौमनसश्च मे भद्रं च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविडं च मे अन्ता च मे दत्ता च मे क्षेमश्च मे कृतिश्च मे विश्वं च मे महच्च मे संविच्च मे ज्ञात्रं च मे सूश्च मे प्रसूश्च मे धीरं च मे रयश्च मे भयं च मे सगं च मे शयनं च मे दूषा च मे सुदिनं च मे ऊर्ज मे सुनृता च मे मयश्च मे रसश्च मे घृतं च मे मधुच मे जगदिश्च मे सपीदिश्च मे कृषिश्च मे वृष्टिश्च मे जैत्रं च मे उद्भिज्यं च मे रयश्च मे रायश्च मे पुष्टं च मे पुष्टिश्च मे विभुज मे प्रभुज मे बहुज मे भूयश्च मे पूर्णं च मे पूर्णतरं च मे क्षितिश्च मे कूयभाश्च मे अन्नं च मे क्षुश्च मे प्रेहयश्च मे यवाश्च मे माशाश्च मे तिलाश्च मे मुख्याश्च मे खल्वाश्च मे गोधूमाश्च मे मधुराश्च मे प्रियङ्गमश्च मे नवश्च मे श्यामागाश्च मे नीवाराश्च मे अस्माच मे मृत्तिकाच मे करयश्च मे पर्वताश्च मे जगदाश्च मे वनस्पतयश्च मे हिरण्यञ्च मे यश्च मे शेषञ्च मे त्रिपुश्च मे श्यामञ्च मे लोहञ्च मे अग्निश्च मे आपश्च मे विरुधश्च मे औषधयश्च मे कृष्णवज्यञ्च मे कृष्णवजापतिश्च मे इन्द्रश्च मे अगोधश्च मे रश्मिश्च मे राभ्यश्च मे दिवतिश्च मे भागवतश्च मे अन्तर्यामश्च मे इन्द्रवायवश्च मे मैत्रावरणश्च मे आस्मनश्च मे प्रतिप्रस्थानश्च मे चक्रश्च मे बन्धीजमाग्रेणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च मे अधिग्राहाश्च मे दिग्राह्याश्च मे इन्द्राग्निश्च मे वैश्वदेवश्च मे मरुद्वितीयाश्च मे माहेन्द्रश्च महादित्यश्च मे सावित्रश्च मे सारस्वतश्च मे औष्णश्च मे वात्रेवतश्च मे हार्योजनश्च मे इद्धमश्च मे बर्हिश्च मे वेदिश्च मे विष्णुयाश्च मे धृतश्च मे ध्रुवदाश्च मे ग्रावावन्दा मृत्य मे सामज मे स्तोमश्च मे जुश्च मे दीक्षा च मे
सपश्च मार्तश्च मे वतञ्च मे होरात्रयो ऋष्या बृहत्तदन्तरे च मे अश्च मे अष्टौ च मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे च समश्च मूर्धा च विष्णुविद्याञ्जायनश्चाञ्जश्च भुवनश्च भुवनश्चाधिपतिश्च इडादेवहोर्मनुर्यज्ञनेर्बृहस्पतिरक्तामुदानि एकं जहाति स्वे देवासोक्तवाज पृथिवीमातर्मामा इगोंसेर्मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतीन् देवेभ्यो वाचमुद्यासगो शुश्रूषेण्या मनुष्येभ्यस्तम्मा देवा अवन्तु सौभायै पितरो न वदन्तु ॐ शान्ति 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 देवो मञ्जुर्होता वरुणो जातवेदाः मन्यं विषैरते मानशीर्या पाहिनो मन्यो तपसा मन्यवीलितो विसंयधये संतुसादि अकृत्तरत्वया इजावयञ्जमन्तं घोषो विजयाय कर्महे विजयशकुदिन्द्र इवानवप्रभोऽस्माकं देहः प्रियन्ते नाम सहरे गृणीमसि विस्मादान्ति शान्तिः ॐ नमो ब्रह्मणे नमोऽस्त्वग्नये नमः पृथिव्यै नमो ओषधीभ्यः याचानदिता तस्यै वाचे नमो नमो वाचे नमो वाचस्पतये नमः ऋषिभ्यो मन्त्रगद्भ्यो मन्त्रपदिभ्यो मामृषय मन्त्रकृतो मन्त्रपदे परादां ऋषिर्मन्त्रकृतो मन्त्रपदे परादां वाचमुद्यासगो श्रोसेण्या मनुष्येभ्यस्तम्मा देवा अवन्तु सौभायै पितरो न वदन्तु ॐ शान्ति शान्ति शान्तिः शन्नो वादपवदां मातरिस्वादन्नस्तपद सूर्यः तेन भूप्रपज्ये भवप्रपज्ये सुप्रपज्ये भूर्भवस्व प्रपज्ये वायुप्रपज्ये नार्तान् देवतान् प्रपज्ये अस्मानमागं प्रपज्ये प्रजापते ब्रह्मगोदं ब्रह्म प्रपज्य ॐ प्रपज्ये अन्तरिक्षं पर्वन्तरं बृहदग्नयः पर्वताश्च यावातस्यास्त्यमानया स्वस्यास्त्यमानसानि प्राणापानो मृत्योर्मापादं प्राणापानो मामाहाविष्टो मयि मेधां मयि प्रजां मयि अग्निर्तेजो दधात मयि मेधां मयि प्रजां मयि इन्द्रियं दधात मयि मेधां मयि प्रजां मयि सूर्यो राजो ददात युभिरक्तिभिः परिपादनस्वना विश्वनाथो भगेभिः तन्नो मित्रावरुणामादहन्तावृतच्छिन्दु पृथिवी उदद्योः तया नक्षत्रः भवतु केशतावृतस्तगा तया वृता तस्वाहस्यामुदानामगुं हित्स्वामत्सदन्दसः वृडाजिदारजयवसु अभीषणस्सखीनामविदाचरित्रूणां शतं भवास्युदिभिः वयस्सुवर्णोपसेदरन्त्रं प्रियमेदार्शयो नाथमानाः अपद्वान्दमूर्णिः बुद्धिचक्षुर्मुग्यस्मान् हृदये भवद्दाः सच्चधर्मश्चैतानिमोत्तिष्ठन्तमनोत्तिष्ठन्तमामागश्रेश्च हरेश्च धृतिश्चतपमेधा प्रतिष्ठा शुद्धा सच्चधर्मश्चैतानि मानोहिताग्रसूर्याभिपश्चन्मनसापनाद ब्रह्मणश्चोदन्यसि ब्रह्मण आनीत्वा ब्रह्मण आवपरमसिदार्दयं पृथिवी ब्रह्मण महीदार्दमेनेन महदन्तर्षवन्दातार्पृथिवीकिं यदेवाम्यधां वेदहन्तारयामि मामद्वेदोदविस्रहत् मेधामनीषे मा विशदागो समञ्जा ॐ शान्ति शान्ति शान्तिः शन्नो मित्रस्य वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुर्विक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि अतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारो ॐ शान्ति शान्ति शान्तिः सहना भवतु सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनामधीतमस्तमाविद्विषावहै ॐ शान्ति शान्ति शान्तिः